विष्णु भगवान के 1000 नाम गुरुदेव जी ने सुनाया, जो एकादशी के दिन सुनने मात्र से फायदा ही फायदा होगा। जय जय गुरुदेव, जय माँ पद्मावती। आनंद से किनका नाम लेना है? हरि नारायण नारायण नारायण, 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 हरि नारायण नारायण नारायण। जैनों के 22वें तीर्थंकर हुए हैं नेमिनाथ भगवान। कौन हुए हैं? नेमिनाथ भगवान। जय गुरुदेव। चचेरे बेटे भाई कृष्ण हुए। कौन? कृष्ण। हाँ, दोनों का बड़े पिता छोटे पिता कृष्ण भगवान। और कृष्ण भगवान को जब विशेष मार्गदर्शन लेना होता तब रेवताचल पर्वत, रेवती नक्षत्र जहाँ गिरा उसको रेवताचल पर्वत बोलते हैं, जिसको आप लोग गिरनार पर्वत बोलते हो। इस रेवताचल पर्वत पर जाके नेमिनाथ जी से आशीर्वाद और सलाह लेके आते कृष्ण भगवान। जरासंध के युद्ध में भी नेमिनाथ भगवान ने कृष्ण भगवान को मार्गदर्शन और आशीर्वाद दिया। ये एक विशेष कृपा है कि हमारे पास ऐसे दुर्लभ कृपा वाली शक्तियां हैं जिनसे कृपा बरस रही है और श्रावण सिद्ध हो रहा है। जय हो। क्या हो रहा है? श्रावण सिद्ध हो रहा है भगवान। चलो अब एक एक कमल चढ़ाना है। विष्णु भगवान को कमल हाथ में लिए हैं, उनको प्रिय है सिद्ध हो कमल रहा और है। तुलसी। जय गुरुदेव। क्या प्रिय है? कमल और तुलसी। तो आपको ये ध्यान रखना है कि सोने की थाली में कमल और तुलसी भरा हो और तुलसी और कमल ले लेके चरण में चढ़ा रहे हैं। मानस पूजा का फल तो जय माँ द्रव्य पद्मावती, पूजा से जय भी जय 1000 गुरुदेव। गुना है, क्योंकि मन अगर एकाग्र नहीं हो तो मानस पूजा हो नहीं सकता। बगैर मन के एकाग्रता भी द्रव्य पूजा हो सकता है, जिसमें एकाग्रता है वही सिद्धि देने वाली है। जय हो, जय गुरुदेव। इसलिए कौन सी पूजा करनी है बहनों? मन पूजा। न पैया भी लगे नहीं, क्या नहीं लगे? पया। एक मानस पैसा लगे पूजा नहीं, करनी है फोकट में। गुरुदेव जी। आनंद। आहा। अभी बोलूं कि आप सबको एक एक सोने की थाली लाओ, यहाँ से भाग जाएं, कल देखे कि पूरी सभा खाली पड़ी है। और फोगट में मन में सोचे कि सोने की थाली, फिर तो हीरे की थाली भी सोचे मोटे बैठे फोगट में। जय जय सब गुरुदेव, जय सोचने मां में पद्मावती। मजा आता है, कितना मजा नहीं आता। हाँ, आनंद ही आनंद। तो अभी सोने की थाली में क्या क्या लेना है? ऐसा नहीं लेना पास में धूप जल रहा हो, ऐसे इधर दीपक जल रहा है, ये भाव, और इधर नैवेद्य फल सब धरे हैं, सामने प्रत्यक्ष भगवान खड़े हैं, कोई मूर्ति नहीं है। जय मां पद्मावती, शंख जय गुरुदेव, चक्र जय श्री गदा पद्म कंठनाल सोई, मेरो तो गिरिधर गोपाल दूसरो न कोई। एक हाथ में शंख, क्या शंख, इस हाथ में चक्र, एक में गदा, एक में पद लेके, नारायण पद में लेके भाई जयंती माला पीताम्बर पहन के प्रसन्न होके हंस रहे हो। उनके नील वर्णीय चरण बादलों के घने बादल, बरसात के बादल की तरह श्याम, मेघ की तरह श्याम सुंदर रूप हो और दुनिया को प्रसन्न करने वाला ये रूप प्रसन्न हो के हमको वरदान और आशीर्वाद दे रहा हो। इस पवित्र रूप के सामने एकादशी के पावन दिन में उनसे कृपा और आशीर्वाद जय माँ प्राप्त पद्मावती, करें। जय जय गुरुदेव। के सुंदर हरे भरे अखंड दलों से हम उनकी पूजा करते, सहस्त्र दल पद्मों से और तुलसी दल से, जिस पर चंदन लगा है। क्या लगा है? चंदन। चंदन लगा है गिरी गुरुदेव का चंदन कमल पर तुलसी दल पर लगने के कारण तुलसी का सुगंध, कमल का सुगंध, चंदन का सुगंध, धूप का सुगंध, अत्तर के सुगंध से चारों तरफ वातावरण सुगंधी हो। उधर एक एक दल चढ़ा चढ़ा के क्या कर रहे हैं? आनंद की बरसात कर रहे हैं। क्या कर रहे हैं? आनंद की बरसात। अच्युतम केशवम कृष्ण दामोदरम राम नारायणम जानकी वल्लभम। अच्युतम केशवम कृष्ण दामोदरम राम नारायणम। जानकी वल्लभ। ओम। अब हम नारायण जी के 1000 नाम सुने। आप सब मानस पूजा करना। पालनहार है भगवान नारायण, उनका काम क्या है जगत में? जय श्री कृष्ण। पालन जय करता। महादेव। आप बोलो कि मेरे बच्चों का अच्छे से परवरिश होना चाहिए, बच्चे खुश होना चाहिए। नारायण प्रसन्न हो गए, आपको कुछ नहीं करना पड़ेगा। पेड़ में डाले हुए पानी ने पेड़ को जैसे हरा भरा किया, नारायण की कृपा आपके बच्चों को हरा भरा कर देगा। अपने आप कृपा बरसेगी। समझ गए? जी भगवान। बिन मेहनती बच्चे। जय जय गुरुदेव, जय माँ वर्ल्ड पद्मावती, के जय नारायण में भगवान आएंगे। की। जय हो। तो ऐसे कल मैंने बहन को बोला था कि नहीं कि आज एक का नारियल मेरे आंख की शक्ति पड़ते ही फूटेगी। बोला क्या? कौन सुना था? बोलते। सभी ने सुना, सभी ने सुना भगवान। तो क्या हुआ? नारियल फूट गया। सभी ने सुना और फूट गया। शक्ति जब प्रभु की होगी तो सब कृपा होती रहेगी। चलो YouTube में देखने वाले मेरे बच्चों, नारायण जी के गदा शंख चक्र पद्मधारी स्वरूप प्रत्यक्ष दर्शन दे रहा हो और दिव्य आभूषण से भरा हुआ ये दिव्य वैजयंती माला पीताम्बरधारी भगवान प्रसन्न हो के आशीर्वाद दे रहा हूँ। पालन कर्ता की प्रसन्नता मिल गई तो इस जीवन को नहीं, आगे के जन्मों को भी हमारे लिए सुगम और सुलभ कर देंगे प्रभु। कल है गुरुवार। जय जय गुरुदेव, कल जय माँ पद्मावती। गुरु सहस्र नाम, शंकर का गुरु रूप है दक्षिणामूर्ति स्वरूप। भगवान what वृक्ष पर बैठ करके गुरु रूप में सनकादि मुनियों को उपदेश देते हैं शंकर जी। जय माँ श्रावण में, पद्मावती। गुरुवार में ये 1000 नाम जिसने सुन लिया, 5 सोमवार नहीं 5 करोड़ सोमवार भी अगर कोई करें, कल के गुरुवार में श्रावण में जो शंकर के गुरु रूप के सहस्र नाम सुनेंगे उनको शिष्य पद प्राप्त होगा शंकर जी से। जय क्या गुरुदेव। प्राप्त होगा? शिष्य पद। हाँ, शिव सहस्र नाम सुनने जय जय गुरुदेव, पद जय माँ प्राप्त होता पद्मावती, है। जय क्या जय प्राप्त गुरुदेव। होता है? भक्त पद। लेकिन दक्षिणामूर्ति सहस्र नाम सुनने से आप सब शंकर के शिष्य बन जाते हो। ये बहुत बड़ी उपलब्धियां हैं संसार में, इसलिए कल कोई ना छोड़े। जय माँ पद्मावती, जय महादेव जी की। पद्मावती सहस्र नाम, क्या नाम? पद्मावती सहस्त्र नाम। पद्मावती। शुक्रवार श्रावण का महीना हो और माँ के 1000 नाम। पद्मिन्यै नमः, पद्मगंधिन्यै नमः, पद्मावती पुण्यगंधायै नमः, सहस्त्रनाम। सुप्रसन्नायै जय जय नमः, गुरुदेव। प्रसादाभिमुख्यै नमः। हे माँ, तेरे नाम भी सुनेंगे हमारे जीवन में। श्रवण, क्या? श्रवण। श्रवण से कौन सा मास बना? श्रावण मास। हाँ, श्रावण तुम लोगों का श्रावण। जय हो, मैं जय हो। गारंटी देता हूँ। जय भगवान। क्या तिर गया? श्रावण। चलो अब अच्छे से सुनते हैं। भगवान नारायण को प्रणाम करके उनकी कृपा हम सब पर बरसे, ऐसे प्रार्थना करते हुए ओम। इस सहस्र नाम को भगवान शंकर ने बनाया है। किन्होंने बनाया है? भगवान शंकर भगवान ने। शंकर ने बनाया और विष्णु की स्तुति की। विष्णु भगवान ने शंकर बनाया, भगवान ने शिव बनाया है। जय जय गुरुदेव। दोनों एक दूसरे की स्तुति करते हैं। तो बनाने वाले मजबूत हो तो शब्दों में कितनी शक्ति होगी। जब शंकर भगवान ने स्वयं ये नाम बनाए हैं तो इन नामों की शक्ति क्या ना, नामधारी की भी कितनी शक्ति है। जो नाम को धारण करते हैं वो विष्णु की शक्ति कितनी ना, वो नाम को बनाने वाले शंकर की कितनी शक्ति। दोनों शक्ति हम पर काम करें और हमारे इस भव और परभव दोनों जन्मों को कल्याणमय कर दें, ऐसे प्रार्थना करते हुए ओम नारायणाय नमः, ओम विश्वस्मै नमः, ओम विष्णवे नमः, ओम वषट्काराय नमः, ओम भूतभव्य भवत्प्रभवे नमः, ओम भूतकृते नमः, ओम भूतभूते भूतभृते नमः, ओम भावाय नमः, ओम भूतात्मने नमः, ओम भूतभावनाय नमः, ओम भूतात्मने नमः, ओम परमात्मने नमः, ओम मुक्तानां परमायै गतये नमः, ओम अव्ययाय नमः, ओम पुरुषाय नमः, ओम साक्षिणे नमः, ओम क्षेत्रज्ञाय नमः, ओम अक्षराय नमः, ओम योगाय नमः, ओम योगविदां नेत्रे नमः, ओम प्रधानपुरुषेश्वराय नमः, ओम नारसिंह बपुसे नमः बों श्रीमते नमः बों केशवाय नमः बों पुरुषोत्तमाय नमः बों सर्वस्मै नमः बों सर्वाय नमः बों शिवाय नमः बों स्थानवे नमः बों भूतादये नमः बों निधये अव्ययाय नमः बों शम्भवाय नमः बों भावनाय नमः बों भर्त्रे नमः बों प्रभवाय नमः बों प्रभवे नमः बों ईश्वराय नमः बों स्वयंभुवे नमः बों शम्भवाय नमः बों आदित्याय नमः बों पुष्कराक्षाय नमः बों महास्मनाय नमः बों अनादिनिधनाय नमः बों धात्रे नमः बों विधात्रे नमः बों धातवे उत्तमाय नमः बों अप्रमेयाय नमः बों ऋषिकेशाय नमः बों पद्मनाभाय नमः बों अमरप्रभवे नमः बों विश्वकर्मणे नमः बों मनवे नमः बों त्वष्ट्रे नमः बों स्तविष्टाय नमः बों स्थविराय ध्रुवाय नमः बों अग्राख्याय नमः बों शाश्वताय नमः बों कृष्णाय नमः बों लोहिताक्षाय नमः बों प्रतर्धनाय नमः बों प्रभूताय नमः बों त्रिककुब्जात्मे नमः बों पवित्राय नमः बों मंगलपराय नमः बों ईशानाय नमः बों प्राणदाय नमः बों प्राणाय नमः बों ज्येष्ठाय नमः बों श्रेष्ठाय नमः बों प्रजापतये नमः बों हिरण्यगर्भाय नमः बों भूगर्भाय नमः बों माधवाय नमः बों मधुसूदनाय नमः बों ईश्वराय नमः बों विक्रमिणे नमः बों धन्विने नमः बों मेधाविने नमः बों विक्रमाय नमः बों क्रमाय नमः बों अनुत्तमाय नमः बों दुरादर्शाय नमः बों कृतज्ञाय नमः बों कृतये नमः बों आत्मवते नमः बों सुरेशाय नमः बों शरणाय नमः बों शर्मणे नमः बों विश्वरेतसे नमः बों प्रजाभवाय नमः बों अत्रे नमः बों संवत्सराय नमः बों व्यालाय नमः बों प्रत्ययाय नमः बों सर्वदर्शनाय नमः बों अजाय नमः बों सर्वेश्वराय नमः बों सिद्धाय नमः बों सिद्धये नमः बों सर्वादये नमः बों अच्युताय नमः बों वृषाकपये नमः बों अमेयात्मने नमः बों सर्वयोगिविनिस्तुताय नमः बों वशवे नमः बों वसुमनसे नमः बों सत्याय नमः बों समात्मने नमः बों असंमिताय नमः बों समाय नमः बों अमोघाय नमः बों पुण्डरीकाक्षाय नमः बों वृषकर्मणे नमः बों वृषाकृतये नमः बों रुद्राय नमः बों बहुशिरसे नमः बों बभ्रवे नमः बों विश्वयोनये नमः बों शुचिस्रवसे नमः बों अमृताय नमः बों शाश्वतस्थानवे नमः बों वरारोहाय नमः बों महातपसे नमः बों सर्वगाय नमः बों सर्वविद्भानवे नमः बों विश्वक्षेणाय नमः बों जनार्दनाय नमः बों वेदाय नमः बों वेदविदे नमः बों अभ्यङ्गाय नमः बों वेदाङ्गाय नमः बों वेदविदे नमः बों कवये नमः बों लोकाध्यक्षाय नमः बों सुराध्यक्षाय नमः बों धर्माध्यक्षाय नमः बों कृताकृताय नमः बों चतुरात्मने नमः बों चतुर्व्यूहाय नमः बों चतुर्दंष्ट्राय नमः बों चतुर्भुजाय नमः बों भ्राजिष्णवे नमः बों भोजनाय नमः बों भोक्त्रे नमः बों सहिष्णवे नमः बों जगदादिजाय नमः बों अनगाय नमः बों विजयाय नमः बों जेत्रे नमः बों विश्वयोनिके नमः बों पुनर्वसवे नमः बों उपेन्द्राय नमः बों वामनाय नमः बों प्रांशवे नमः बों अमोघाय नमः बों शुचये नमः बों ऊर्जिताय नमः बों अतीन्द्रियाय नमः बों संग्रहाय नमः बों सर्गाय नमः बों धृतात्मने नमः बों नियमाय नमः बों यमाय नमः बों वेद्याय नमः बों वैद्याय नमः बों सदा योगिने नमः बों वीरग्ने नमः बों माधवाय नमः बों मदवे नमः बों अतीन्द्रियाय नमः बों महामायाय नमः बों महोत्साहाय नमः बों महाबलाय नमः बों महाबुद्धये नमः बों महावीर्याय नमः बों महाशक्तये नमः बों महाद्युतये नमः बों अनिर्दश्य वपुषे नमः बों श्रीमते नमः बों अमेयात्मने नमः बों महादृदृशे नमः बों महेशवासाय नमः बों महीभर्त्रे नमः बों श्रीनिवासाय नमः बों सतां गतये नमः बों अनिरुद्धाय नमः बों सुरानन्दाय नमः बों गोविन्दाय नमः बों गोविदां पतये नमः बों मरीचये नमः बों दमनाय नमः बों हंसाय नमः बों सुपर्णाय नमः बों भुजगोत्तमाय नमः बों हिरण्यनाभाय नमः बों सुतपसे नमः बों पद्मनाभाय नमः बों प्रजापतये नमः बों। अमृतयवे नमः बों सर्वदृशे नमः बों सिंहाय नमः बों संधात्रे नमः बों संधिमते नमः बों स्थिराय नमः बों अजाय नमः बों दुर्मर्शनाय नमः बों शास्त्रे नमः बों विष्णुतात्मने नमः बों सुरारिग्ने नमः बों गुरवे नमः बों गुरुतमाय नमः बों दाम्ने नमः बों सत्याय नमः बों सत्यपराक्रमाय नमः बों निमिषाय नमः बों अनिमिषाय नमः बों स्रग्विणे नमः बों वाचस्पतये उदार्ये नमः बों अग्रण्ये नमः बों ग्रामण्ये नमः बों श्रीमते नमः बों न्यायाय नमः बों नेत्राय नमः बों समीरणाय नमः बों सहस्रमूर्ध्ने नमः बों विश्वात्मने नमः बों सहस्राक्षाय नमः बों सहस्रपदे नमः बों आवर्तनाय नमः बों निवृतात्मने नमः बों संवृताय नमः बों संप्रवर्धनाय नमः बों अहं संवर्तकाय नमः बों भन्नये नमः बों अनिलाय नमः बों धरणीधराय नमः बों सुप्रसादाय नमः बों प्रसन्नात्मने नमः बों विश्वदृशे नमः बों विश्वभुजे नमः बों विभवे नमः बों सत्कर्त्रे नमः बों सत्कृताय नमः बों साधवे नमः बों जाह्नवे नमः बों नारायणाय नमः बों नराय नमः बों असङ्ख्येयाय नमः बों अप्रमेयात्मने नमः बों विशिष्टाय नमः बों शिष्टकृते नमः बों शुचये नमः बों सिद्धार्थाय नमः बों सिद्धसङ्कल्पाय नमः बों सिद्धिदाय नमः बों सिद्धिसाधनाय नमः बों वृषाहिने नमः बों वृषभाय नमः बों विष्णवे नमः बों वृषपर्वणे नमः बों वृषोदराय नमः बों वर्धनाय नमः बों वर्धमानाय नमः बों विविक्ताय नमः बों श्रुतिसागराय नमः बों सुभुजाय नमः बों दुर्धराय नमः बों वाग्मिने नमः बों महेन्द्राय नमः बों वसुधाय नमः बों वसवे नमः बों नैकरूपाय नमः बों बृहद्रूपाय नमः बों शिपिविष्टाय नमः बों प्रकाशनाय नमः बों ओजस्तेजोद्युतिधराय नमः बों प्रकाशात्मने नमः बों प्रतापनाय नमः बों रुद्धाय नमः बों स्पष्टाक्षराय नमः बों मन्त्राय नमः बों चन्द्रांशवे नमः बों भास्करद्युतये नमः बों अमृतांशुद्धवाय नमः बों भानवे नमः बों शशबिन्दवे नमः बों सुरेश्वराय नमः बों औषधाय नमः बों जगतक्षेतवे नमः बों सत्यधर्मपराक्रमाय नमः बों भूतभव्यभवन्नाथाय नमः बों पवनाय नमः बों पावनाय नमः बों अनलाय नमः बों कामग्ने नमः बों कामकृते नमः बों कान्ताय नमः बों कामाय नमः बों कामप्रदाय नमः बों प्रभवे नमः बों युगाधिकृते नमः बों युगावर्ताय नमः बों नैकमायाय नमः बों महाशनाय नमः बों अदृश्याय नमः बों अव्यक्तरूपाय नमः बों सहस्रजिते नमः बों अनन्तजिते नमः बों इष्टाय नमः बों अवशिष्टाय नमः बों शिष्टेष्टाय नमः बों शिखण्डिने नमः बों नहुषाय नमः बों वृषाय नमः बों क्रोधज्ञे नमः बों क्रोधकृत्कर्त्रे नमः बों विश्वबाहवे नमः बों महीधराय नमः बों अच्युताय नमः बों प्रतिष्ठाय नमः बों प्रतिथाय नमः बों प्राणाय नमः बों प्राणदाय नमः बों भासवानुजाय नमः बों अपां निधये नमः बों अधिष्ठानाय नमः बों अप्रमत्ताय नमः बों प्रतिष्ठिताय नमः बों स्कन्दाय नमः बों स्कन्दधराय नमः बों दुर्गाय नमः बों वरदाय नमः बों वायुवागणाय नमः बों वासुदेवाय नमः बों बृहद्भानवे नमः बों आदिदेवाय नमः बों पुरन्दराय नमः बों अशोकाय नमः बों तारणाय नमः बों ताराय नमः बों सूराय नमः बों शौरये नमः बों जनेश्वराय नमः बों अनुकूलाय नमः बों सतावर्ताय नमः बों पद्मिने नमः बों पद्मनिभेक्षणाय नमः बों पद्मनाभाय नमः बों अरविन्दाक्षाय नमः बों पद्मगर्भाय नमः बों स्वापनाय नमः बों स्ववशाय नमः बों व्यापिने नमः बों नैकात्मने नमः बों नैककर्मकृते नमः बों वत्सराय नमः बों वत्सलाय नमः बों वत्सिने नमः बों रत्नगर्भाय नमः बों धनेश्वराय नमः बों धर्मगुपे नमः बों धर्मकृते नमः बों धर्मिणे नमः बों सते नमः बों असते नमः बों क्षराय नमः बों अक्षराय नमः बों अविज्ञात्रे नमः बों सहस्रांशवे नमः बों विधात्रे नमः बों कृतलक्षणाय नमः बों गभस्नीमेशये नमः बों सत्त्वस्थाय नमः बों सिंहाय नमः बों भूतमहेश्वराय नमः बों आदिदेवाय नमः बों महादेवाय नमः बों देवेशाय नमः बों देवभृद्गुरवे नमः बों उत्तरस्मै नमः बों। गोपतये नमः बों गोप्त्रे नमः बों ज्ञानगम्याय नमः बों पुरातनाय नमः बों शरीरभूतभृते नमः बों भोक्त्रे नमः बों कपीन्द्राय नमः बों भूरिदक्षिणाय नमः बों सोमपाय नमः बों अमृतपाय नमः बों सोमाय नमः बों पुरुजिते नमः बों पुरुषोत्तमाय नमः बों विनयाय नमः बों जयाय नमः बों सत्यसन्धाय नमः बों दाचार्हाय नमः बों सत्पतां नमः बों जीवाय नमः बों विनयिता साक्षिणे नमः बों मुकुन्दाय नमः बों अमितविक्रमाय नमः बों अम्बोनिधये नमः बों अनन्तात्मने नमः बों महोदधिसध्याय नमः बों अन्तकाय नमः बों अजाय नमः बों महार्हाय नमः बों स्वाभाव्याय नमः बों जितामित्राय नमः बों प्रमोदनाय नमः बों आनन्दाय नमः बों नन्दनाय नमः बों नन्दाय नमः बों सत्यधर्माय नमः बों त्रिविक्रमाय नमः बों महर्षये कपिलाचार्याय नमः बों कृतज्ञाय नमः बों मेदिनीपतये नमः बों त्रिपदाय नमः बों त्रिदशाध्यक्षाय नमः बों महाशृङ्गाय नमः बों कृतान्तकृते नमः बों महावराहाय नमः बों गोविन्दाय नमः बों सुशेषणाय नमः बों कनकाङ्गदिने नमः बों गुह्याय नमः बों गभीराय नमः बों गहनाय नमः बों गुप्ताय नमः बों चक्रगदाधराय नमः बों वेदसे नमः बों स्वाङ्गाय नमः बों अजिताय नमः बों कृष्णाय नमः बों दृढाय नमः बों सहर्षणाच्युताय नमः बों शङ्कर्षणायाच्युताय नमः बों वरुणाय नमः बों वारुणाय नमः बों वृक्षाय नमः बों पुष्कराक्षाय नमः बों महामनसे नमः बों भगवते नमः बों भगग्ने नमः बों आनन्दिने नमः बों वनमालिने नमः बों मलायुधाय नमः बों आदित्याय नमः बों ज्योतिरादित्याय नमः बों सहिष्णवे नमः बों गतिसत्तमाय नमः बों सुदन्वने नमः बों खण्डपरसवे नमः बों दारुणाय नमः बों द्रविणप्रदाय नमः बों दिविस्पृशे नमः बों सर्वदृग्व्यासाय नमः बों वाचस्पतये अयोनिजाय नमः बों त्रिसाम्ने नमः बों सामगाय नमः बों साम्ने नमः बों निर्वाणाय नमः बों वेजसाय नमः बों बीजसे नमः बों सन्न्यासकृते नमः बों शमाय नमः बों शान्ताय नमः बों निष्ठाय नमः बों शान्त्ये नमः बों परायणाय नमः बों शुभाङ्गाय नमः बों शान्तिदाय नमः बों स्रष्ट्रे नमः बों कुमुदाय नमः बों कुबलेशयाय नमः बों गोहिताय नमः बों गोपतये नमः बों गोप्त्रे नमः बों वृषभाक्षाय नमः बों वृषप्रियाय नमः बों अनिवर्तिने नमः बों निवृतात्मने नमः बों संक्षेत्रे नमः बों क्षेमकृते नमः बों शिवाय नमः बों श्रीवत्सवक्षसे नमः बों श्रीवासाय नमः बों श्रीपतये नमः बों श्रीमताम्बराय नमः बों श्रीदाय नमः बों श्रीशाय नमः बों श्रीनिवासाय नमः बों श्रीनिधये नमः बों श्रीविभावनाय नमः बों श्रीधराय नमः बों श्रीकराय नमः बों श्रेयसे नमः बों श्रीमते नमः बों लोकत्रयाश्रयाय नमः बों स्वक्षाय नमः बों स्वङ्गाय नमः बों सतानन्दाय नमः बों नन्दिने नमः बों ज्योतिर्गणेश्वराय नमः बों विजितात्मने नमः बों अविधेयात्मने नमः बों सत्कीर्तये नमः बों छिन्नसंशयाय नमः बों उदीर्णाय नमः बों सर्वदक्षक्षुषे नमः बों अनीशाय नमः बों शाश्वतस्थिराय नमः बों भूषयाय नमः बों भूषणाय नमः बों भूतये नमः बों विशोकाय नमः बों शोकनाशनाय नमः बों अर्चिस्मते नमः बों अर्चिताय नमः बों कुम्भाय नमः बों विशुद्धात्मने नमः बों विशोधनाय नमः बों अनिरुद्धाय नमः बों अप्रतिरताय नमः बों प्रद्युम्नाय नमः बों अमितविक्रमाय नमः बों कालनेमिनित्ने नमः बों वीराय नमः बों शौर्ये नमः बों सूरजनेश्वराय नमः बों त्रिलोकात्मने नमः बों त्रिलोकेशाय नमः बों केशवाय नमः बों केशिग्ने नमः बों हरये नमः बों कामदेवाय नमः बों कामपालाय नमः बों कामिने नमः बों कान्ताय नमः बों कृतागमाय नमः बों अनिर्देश्य वपुषे नमः बों विष्णवे नमः बों वीराय नमः बों अनन्ताय नमः बों धनञ्जयाय नमः बों ब्रह्मण्याय नमः बों ब्रह्मकृते नमः बों ब्राह्मणे नमः बों ब्रह्मणे नमः बों ब्रह्मविवर्धनाय नमः बों ब्रह्मविदे नमः बों ब्राह्मणाय नमः बों ब्रह्मिणे नमः बों ब्रह्मज्ञाय नमः बों ब्राह्मणप्रियाय नमः बों महाक्रमाय नमः बों महाकर्मणे नमः बों महातेजसे नमः बों महोरगाय नमः बों महाक्रतवे नमः बों महायज्वने नमः बों महायज्ञाय नमः बों महाहविषे नमः बों स्तव्याय नमः बों स्तवप्रियाय नमः बों स्तोत्राय नमः बों स्तुतये नमः बों स्तोत्रे नमः बों। रणप्रियाय नमः बं पूर्णाय नमः बं पूरयित्रे नमः बं पुण्याय नमः बं पुण्यकीर्तये नमः बं अनामयाय नमः बं मनोजवाय नमः बं तीर्थङ्कराय नमः बं वसुरेतसे नमः बं वसुप्रदाय नमः बं वासुदेवाय नमः बं वसवे नमः बं वसुमनसे नमः बं हविषे नमः बं सद्गतये नमः बं सत्कृतये नमः बं सत्तायै नमः बं सद्भवते नमः बं सत्परायणाय नमः बं शूरसेनाय नमः बं यदुश्रेष्ठाय नमः बं सन्निवासाय नमः बं सुयामुनाय नमः बं भूतावासाय नमः बं वासुदेवाय नमः बं सर्वासुनिलयाय नमः बं अनलाय नमः बं दर्पग्ने नमः बं दर्पदाय नमः बं दृप्ताय नमः बं दुर्धराय नमः बं अपराजिताय नमः बं विश्वमूर्तये नमः बं महामूर्तये नमः बं दीप्तमूर्तज्ञे नमः बं अमृतिमते नमः बं अनेकमूर्तये नमः बं अव्यक्ताय नमः बं शतमूर्तये नमः बं शताननाय नमः बं एकस्मै नमः बं नैकाय नमः बं शवाय नमः बं काय नमः बं कस्मै नमः बं यस्मै नमः बं तस्मै नमः बं पदायानुत्तमाय नमः बं लोकबन्धवे नमः बं लोकनाथाय नमः बं माधवाय नमः बं भक्तवत्सलाय नमः बं सुवर्णवर्णाय नमः बं हेमाङ्गाय नमः बं वराङ्गाय नमः बं चन्दनाङ्गदिने नमः बं वीरग्ने नमः बं विषमाय नमः बं शून्याय नमः बं दुर्तशिषे नमः बं अचलाय नमः बं छलाय नमः बं अमानिने नमः बं मानवाय नमः बं मान्याय नमः बं लोकस्वामिने नमः बं त्रिलोकदृशे नमः बं सुमेधसे नमः बं मेधृजाय नमः बं धन्याय नमः बं सत्यमेधसे नमः बं धराधराय नमः बं तेजोवृषाय नमः बं दुतिधराय नमः बं सर्वशास्त्रभृताम्बराय नमः बं प्रग्रहाय नमः बं निग्रहाय नमः बं व्यग्राय नमः बं नैकशृङ्गाय नमः बं गदाग्रजाय नमः बं चतुर्मूर्तये नमः बं चतुर्बाहवे नमः बं चतुर्व्यूहाय नमः बं चतुर्गतये नमः बं चतुरात्मने नमः बं चतुर्भावाय नमः बं चतुर्वेदविदे नमः बं एकपदे नमः बं समावर्ताय नमः बं अनिवृत्तात्मने नमः बं दुर्जयाय नमः बं दुरतिक्रमाय नमः बं दुर्लभाय नमः बं दुर्गमाय नमः बं दुर्गाय नमः बं दुरावासाय नमः बं दुरारिग्ने नमः बं शुभाङ्गाय नमः बं लोकसारङ्गाय नमः बं सुतन्तवे नमः बं तन्तुवर्धनाय नमः बं इन्द्रकर्मणे नमः बं महाकर्मणे नमः बं कृतकर्मणे नमः बं कृतागमाय नमः बं उद्भवाय नमः बं सुन्दराय नमः बं सुन्दाय नमः बं रत्नाभाय नमः बं सुलोचनाय नमः बं अर्काय नमः बं वाजसनाय नमः बं शृङ्गिणे नमः बं जयन्ताय नमः बं सर्वविजयिने नमः बं सुवर्णबिन्दवे नमः बं अक्षोभ्याय नमः बं सर्वभागीश्वरेश्वराय नमः बं महाहृदयाय नमः बं महागर्ताय नमः बं महाभूताय नमः बं महानिधये नमः बं कुमुदाय नमः बं कुन्दराय नमः बं कुन्दाय नमः बं पर्जन्याय नमः बं पामनाय नमः बं अनिलाय नमः बं अमृताशाय नमः बं अमृतवपुषे नमः बं सर्वज्ञाय नमः बं सर्वतोमुखाय नमः बं सुलभाय नमः बं सुव्रताय नमः बं सिद्धाय नमः बं शत्रुजिते नमः बं शत्रुतापनाय नमः बं न्यग्रोधाय नमः बं उदुम्बराय नमः बं अश्वत्थाय नमः बं चाणूरान्ध्रनिषूदनाय नमः बं सहस्रार्चिसे नमः बं सप्तजिह्वाय नमः बं सप्तैदसे नमः बं सप्तवागणाय नमः बं अमूर्तये नमः बं अनगाय नमः बं अचिन्त्याय नमः बं भयकृते नमः बं भयनाशनाय नमः बं अनवे नमः बं बृहते नमः बं कृशाय नमः बं स्थूलाय नमः बं गुणभृते नमः बं निर्गुणाय नमः बं महते नमः बं अद्रुताय नमः बं स्वद्रुताय नमः बं स्वास्याय नमः बं प्राग्वंशाय नमः बं वंशवर्धनाय नमः बं भारभृते नमः बं कथिताय नमः बं योगिने नमः बं योगीशाय नमः बं सर्वकामदाय नमः बं आश्रमाय नमः बं श्रमणाय नमः बं श्रामाय नमः बं सुपर्णाय नमः बं वायुवागणाय नमः बं धनुर्धराय नमः बं धनुर्वेदाय नमः बं दण्डाय नमः बं दमयित्रे नमः बं दमाय नमः बं अपराजितमाय नमः बं अपराजिताय नमः बं सर्वसहाय नमः बं नियन्त्रे नमः बं अनियमाय नमः बं अयमाय नमः बं सत्पपते नमः बं सात्विकाय नमः बं सत्याय नमः बं सत्यधर्मपरायणाय नमः बं अभिप्रायाय नमः बं प्रियार्हाय नमः बं अर्हाय नमः बं प्रियकृते नमः बं। प्रीतिवर्धनाय नमः। बम विहाय सगतये नमः। बम ज्योतिषे नमः। बम सुरुचये नमः। बम हुतभुजे नमः। बम विभवे नमः। बम रवये नमः। बम विरोचनाय नमः। बम सूर्याय नमः। बम सवित्रे नमः। बम रविलोचनाय नमः। बम अनंताय नमः। बम हुतभुजे नमः। बम भोक्त्रे नमः। बम सुखदाय नमः। बम नैकजाय नमः। बम अग्रजाय नमः। बम अनिर्भिन्नाय नमः। बम सदामर्षिणे नमः। बम लोकाधिष्ठानाय नमः। बम अद्भुताय नमः। बम सनाते नमः। बम सनातनतमाय नमः। बम कपिलाय नमः। बम कपये नमः। बम अप्ययाय नमः। बम स्वस्तिदाय नमः। बम स्वस्तिकृते नमः। बम स्वस्तये नमः। बम स्वस्तिभुजे नमः। बम स्वस्ति दक्षिणाय नमः। बम अरौद्राय नमः। बम कुण्डनिले नमः। बम चक्रिणे नमः। बम विक्रमिणे नमः। बम ऊर्जितशासनाय नमः। बम शब्दादिगाय नमः। बम शब्दपथ सहाय नमः। बम शिशिराय नमः। बम सर्वरीकराय नमः। बम अक्रूराय नमः। बम पेशलाय नमः। बम दक्षाय नमः। बम दक्षिणस्यै नमः। बम क्षमिनाम्बराय नमः। बम विद्वतमाय नमः। बम वीतभयाय नमः। बम पुण्यश्रवणकीर्तनाय नमः। बम उत्तारणाय नमः। बम दुष्कृतिघ्ने नमः। बम पुण्याय नमः। बम दुःस्वप्ननाशनाय नमः। बम वीरघ्ने नमः। बम रक्षणाय नमः। बम सद्भ्यो नमः सद्भयो नमः। बम जीवनाय नमः। बम पर्यवस्थिताय नमः। बम अनन्तरूपाय नमः। बम अनन्तश्रिये नमः। बम जितमन्यवे नमः। बम भयापहाय नमः। बम चतुरस्राय नमः। बम गभीरात्मने नमः। बम विदिशाय नमः। बम व्यादिशाय नमः। बम दिशाय नमः। बम अनादये नमः। बम भूर्भुवे नमः। बम लक्ष्म्यै नमः। बम सुवीराय नमः। बम रुचिराङ्गदाय नमः। बम जननाय नमः। बम जनजन्मादये नमः। बम भीमाय नमः। बम भीमपराक्रमाय नमः। बम आधारनिलयाय नमः। बम अदात्रे नमः। बम पुष्पहासाय नमः। बम प्रजागराय नमः। बम ऊर्ध्वगाय नमः। बम सत्पताचाराय नमः। बम प्राणदाय नमः। बम प्रणवाय नमः। बम पनाय नमः। बम प्रमाणाय नमः। बम प्राणनिलयाय नमः। बम प्राणभृते नमः। बम प्राणजीवनाय नमः। बम तत्त्वाय नमः। बम तत्त्वविदे नमः। बम एकात्मने नमः। बम जन्म मृत्युजरातिकाय नमः। बम पूर्ववस्वहस्त्रवे नमः। बम ताराय नमः। बम सवित्रे नमः। बम प्रपितामहाय नमः। बम यज्ञाय नमः। बम यज्ञपतये नमः। बम यज्ञिने यज्ञने नमः। बम यज्ञांगाय नमः। बम यज्ञवाहनाय नमः। बम यज्ञभृते नमः। बम यज्ञकृते नमः। बम यज्ञिने नमः। बम यज्ञभुजे नमः। बम यज्ञसाधनाय नमः। बम यज्ञान्तकृते नमः। बम यज्ञगुह्याय नमः। बम अन्नाय नमः। बम अन्नादाय नमः। बम आत्मयोनये नमः। बम स्वयं जाताय नमः। बम वैखानाय नमः। बम सामगायनाय नमः। बम देवकीनन्दनाय नमः। बम सृष्ट्रे नमः। बम क्षितीशाय नमः। बम पापनाशनाय नमः। बम शङ्खभृते नमः। बम नन्दकिने नमः। बम चक्रिणे नमः। बम शारङ्गधर्मणे नमः। बम गदाधराय नमः। बम स्ताङ्गपाणये नमः। व्रताङ्गपाणये नमः। बम अक्षोभ्याय नमः। बम सर्वप्रहरणायुधाय नमः। बम नमो नारायणाय। बम नमो नारायणाय। बम नमो नारायणाय। ओम नमो नारायणाय। बम नमो नारायणाय। बम नमो नारायणाय। बम नमो नारायणाय। ओम नमो नारायणाय। आनंद को बढ़ाने वाले भगवान की आज आराधना हो रही है। बोलो नारायण भगवान की जय। हाँ, ध्यान रखना, नारायण का ये स्तुति आपका मंगल सर्व कल्याण करता है। क्या करता है? सर्व कल्याण।